श्रीकालभैरवस्तोत्रम्। नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमो चिन्त्य प्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायाति घोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वंशकराय राजन्य मौलन्यस्तनिजाध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालने नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय। नमः खट्वाङ्गधारिणे। विभूतिविलसद्भाल नेत्रायार्धेन्दुमालिने। कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमोऽचिन्त्य प्रभावाय त्रिशूलायुधधारिणे। नमः खड्गमहाधार हृतत्रैलोक्यभीतये। पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने। कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने। नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने। विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने। निजभक्तजनोद्दाम हर्षप्रवरदायिने। नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने। अनन्तदुःखसंसार पारावारान्तदर्शिने। नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे। वंशकराय राजन्य मौलन्यस्तनिजाध्रये। नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने। आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने। दिगम्बराय महते पिशाचाकृतिशालने। नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे। ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने। नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये। विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने। दिगम्बराय कालाय नमः खट्वाङ्गधारिणे। विभूतिविलसद्भाल नेत्रायार्धेन्दुमालिने। कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमोऽचिन्त्य प्रभावाय। त्रिशूलायुधधारिणे। नमः खड्गमहाधार हृतत्रैलोक्यभीतये। पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने। कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने। नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने। विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने। निजभक्तजनोद्दाम हर्षप्रवरदायिने। नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने। अनन्तदुःखसंसार पारावारान्तदर्शिने। नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे। वंशकराय राजन्य मौलन्यस्तनिजाध्रये। नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने। आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने। दिगम्बराय महते पिशाचाकृतिशालने। नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे। ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने। नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये। विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने। दिगम्बराय कालाय नमः खट्वाङ्गधारिणे। विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने। कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे। नमः खड्गमहाधार हृतत्रैलोक्यभीतये। पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने नमः। क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने निजभक्तजनोद्दाम हर्षप्रवरदायिने नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने अनन्तदुःखसंसार पारावारान्तदर्शिने नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे वंशकराय राजन्य मौलन्यस्तनिजाध्रये नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने आनन्दमूर्तये तुभ्यं शमशाननिलयायते वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने दिगम्बराय महते पिशाचाकृतिशालने नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने दिगम्बराय कालाय नमः खट्वाङ्गधारिणे विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने कुमारप्रभवे तुभ्यं वटुकाय महात्मने नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे नमः खड्गमहाधार हृतत्रैलोक्यभीतये पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने। नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने। विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने। निजभक्तजनोद्दाम हर्षप्रवरदायिने। नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने। अनन्तदुःखसंसार पारावारान्तदर्शिने। नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे। वंशकराय राजन्य मौलन्यस्तनिजाध्रये। नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने। आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने। दिगम्बराय महते पिशाचाकृतिशालने। नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे। ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने। नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये। विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने। दिगम्बराय कालाय नमः खट्वाङ्गधारिणे। विभूतिविलसद्भाल नेत्रायार्धेन्दुमालिने। कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे। नमः खड्गमहाधार हृतत्रैलोक्यभीतये। पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने। कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने। नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने। विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने। निजभक्तजनोद्दाम हर्षप्रवरदायिने। नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने। अनन्तदुःखसंसार पारावारान्तदर्शिने। नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे। वंशकराय राजन्य मौलन्यस्तनिजाध्रये। नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने। आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने। दिगम्बराय महते पिशाचाकृतिशालने। नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे। ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने। नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये। विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने। दिगम्बराय कालाय नमः खट्वाङ्गधारिणे। विभूतिविलसद्भाल नेत्रायार्धेन्दुमालिने। कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे। नमः खड्गमहाधार हृतत्रैलोक्यभीतये। पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने। कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने। नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने। विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने। निजभक्तजनोद्दाम हर्षप्रवरदायिने। नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने। अनन्तदुःखसंसार। पारावारान्तदर्शिने। नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे। वंशकराय राजन्य मौलन्यस्तनिजाध्रये। नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने। आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने। दिगम्बराय महते पिशाचाकृतिसालने। नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे। ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने। नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। नमो भैरवदेवाय नित्यानन्दमूर्तये। विधिशास्त्रान्तमार्गाय वेदशास्त्रार्थदर्शिने। दिगम्बराय कालाय नमः खट्वाङ्गधारिणे। विभूतिविलसद्भाल नेत्रायार्धेन्दुमालने। कुमारप्रभवे तुभ्यं वटुकाय महात्मने। नमो चिन्त्यप्रभावाय त्रिशूलायुधधारिणे। नमः खड्गमहाधार हृतत्रैलोक्यभीतये। पूरितविश्वविश्वाय विश्वपालाय ते नमः। भूतावासाय भूताय भूतानां पतये नमः। अष्टमूर्ते नमस्तुभ्यं कालकालाय ते नमः। कं कालायातिघोराय क्षेत्रपालाय कामिने। कलाकाष्ठादिरूपाय कालाय क्षेत्रवासिने। नमः क्षेत्रजिते तुभ्यं विराजे ज्ञानशालिने। विद्यानां गुरुवे तुभ्यं विधिनां पतये नमः। नमः प्रपञ्चदोर्दण्ड दैत्यदर्पविनाशने। निजभक्तजनोद्दाम हर्षप्रवरदायिने। नमो जम्भारिमुख्याय नामेश्वर्याष्टदायिने। अनन्तदुःखसंसार पारावारान्तदर्शिने। नमो जम्भाय मोहाय द्वेषायोच्चाटकारिणे। वंशकराय राजन्य मौलन्यस्तनिजाध्रये। नमो भक्तापदां हन्त्रे स्मृतिमात्रार्थदर्शिने। आनन्दमूर्तये तुभ्यं शमशाननिलयायते। वेतालभूतकुष्माण्ड ग्रहसेवाविलासिने। दिगम्बराय महते पिशाचाकृतिशालने। नमो ब्रह्मादिभरवध्यं पदरेणुवरायुषे। ब्रह्मादिग्रासदक्षाय निःफलाय नमो नमः। नमः काशीनिवासाय नमो दण्डकवासिने। नमोऽनन्तप्रबोधाय भैरवाय नमो नमः। श्रीकालभैरवस्तोत्रम्। श्रीकालभैरवार्पणमस्तु। ॐ श्रीकालभैरवाय नमः।